हरिः ॐ इदं विष्णुर्विचक्रमेद्रेधानि दधे पदं समूढमस्य पाग्गुसुरे स्वाहा यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ चरणारविन्दाभ्यां नमः। सायं पूजनार्थे चन्दनं समर्पयामि। त्वाङ्गन्धर्वाघनौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतान् समर्पयामि। सौभाग्यमङ्गलद्रव्यसमर्पणम् अहिरिव भोगैः परजेति बाहुञ्जाय हेतिं परिबाधमानः। हस्तघ्नो विश्वाभयुनान् विद्वान् पुमान् भूमाग्गुसम्परिपातु विश्वदाः। सौभाग्यमङ्गलद्रव्याणि समर्पयामि। पुष्पसमर्पणं यत्पूरुखं व्यदधुः प्रतिधा व्यकल्पयन्। मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते। कालोद्भवति पुष्पाणि समर्पयामि। सायंकाले उपहार नैवेद्यं निवेदयामि।